नमो नमः। शास्त्री तृतीय खंड के जो व्याकरण प्रतिष्ठा विषयक छात्र हैं उन सबों के लिए, जैसे मैं कल एक अनुबंध का पाठ किया था, जो विद्याधनम सर्वधम प्रधानम। तो कल तो विद्या की बात थी। आज हम लोग जिस विषय से, जिस परिवेश से निकल रहे हैं, तो व्याकरण विषय आज की मुख्य विषय उपस्थापन कर रहे हुए हैं, जो संस्कृत वाङ्मये व्याकरणस्य स्थान। संस्कृत वाङ्मय में व्याकरण का कैसा स्थान है, इसी संबंध में कहा गया है। जो भारतवर्षमिदं धर्म प्रधानम सुखैक हेतु धर्मश्च वेद तन्मूलक स्मृति पुराण रामायण महाभारतादि शब्द प्रमाण विद्यः वेदश्च खडंगः खट्स्वेंगेषु च व्याकरणं प्रधानमिति भारतीय जीवन दर्पणायिते संस्कृत वाङ्मये व्याकरणस्य महत्त्वम्। यद्यपि वेदादारभ्य काव्यं यावत् प्रसिद्धचरम महानुबन्नखिलशास्त्रभासकतया च जयति, तथापि तन्महत्त्वं विवेचितं सत कांचनम स्फुटतां नूनं गच्छेदिति तद्विवेचनं प्रस्तूयते। सर्वप्रथम व्याकरणस्य परिभाषा। तो व्याक्रियते व्युत्पाद्यन्ते प्रकृति प्रत्यय विभाग तदर्थ विभाग विभागत तत अन्वय बोध विषयक ज्ञानम अनेनीति व्याकरणम शब्दानुशासन शास्त्रम प्रकृति प्रत्यय विभाग ततद अर्थ विभाग तत अन्वय बोध शाब्द बोध विषयक पदार्थ ज्ञान रूपा या व्युत्पत्तिश तत्साधनम शास्त्रम इति यावत्। तदुक्तम अभियुक्तैः विविक्ताः साधवः शब्दाः प्रकृत्यादि विभागतो ज्ञाप्यन्ते, तेन तत्शास्त्र मत्र शब्दानुशासनम्। व्याकरण शब्दानुशासनयोः पर्यायता। व्याकरणं शब्दानुशासनञ्च पर्याय शब्दौ। यतो व्यांगपूर्वकात् क्रीधातोः करणे लुटि व्याकरणम् इति, अनुपूर्वकात् सासुधातोः करणे लुटि अनुशासनम् शब्दानुशासनम् शब्दानुशासनम् इति व्युत्पत्तिदृष्ट्या अनयोः पर्यायता सिद्ध्यति। डॉक्टर कपिलदेवोपि पुष्णातिदं यत् व्याक्रियन्ते शब्दा अनेनेति व्याकरणम् अनुशिष्यन्ते शब्दा अनेनेति इति अनुशासनम्। डॉक्टर सत्यकाम वर्मा महोदय मते व्याकरण शब्द निरुक्तिरेवं वर्तते। प्रबुद्ध मन की विश्लेषण शक्ति का नाम ही व्याकरण है। व्याकरोत इति भगवान पतंजलिरपि व्याकरणस्य शब्दानुशासनमिति संज्ञाम् अभिदधन सूत्रमेव व्याकरणमिति स्वकीयं सिद्धान्तं स्थापयति। व्याकरणस्य प्रयोजनम्। इह जगति यावन्तो हि व्यवहारास्ते शब्दाधीनाः यथोक्तं दण्डिना इदम् अन्धतमं कृष्णस्नम जायेत भुवनत्रयम् यदि शब्दाद्वयं ज्योतिरासंसारं न दीप्यते। भाषायाः स्वरूपपक्ष रक्षा च व्याकरणाधीना। अतएव प्रायः सर्वासां विकसितानां भाषाणां व्याकरणानि निर्मीयन्त। अतो विश्वभाषासु प्राचीनानां प्रायः सर्वासां भाषाणां जनन्याः संस्कृतभाषायाः अपि स्वरूपं प्रदेश जलवायु
प्रवृत्तिकारणेन यथा विकृतं न भवेत् तथा भाव्यतां तदर्थ किंचन सरलं साधनम् अन्वेष्टुं प्रवृत्तानां च चतुर्चेतसां विदुषां चेतसः झटिति व्याकरणमेव निपतितम्। व्याकरणेन हि शब्दाः व्याक्रियन्ते। व्याकृताश्च शब्दा यथा प्रयोग नियमं शिष्टैः प्रयुक्ताः संस्कृत शब्दा भाषा पदवीं यान्ति। इत्थं भाषायाः स्वरूपरक्षणमेव न केवलं प्रयोजनम् अपितु तस्या विकासोऽपि व्याकरणाधीनः। साम्प्रतं हि प्रत्यक्षम् अनुभूयते यद् हिंदी भाषाया अनन्ताः परिभाषिकाः शब्दाः संस्कृत व्याकरण बलेनैव निर्मीयन्ते। अतः संस्कृत भाषायाः स्वरूपस्य रक्षा तस्या विकासश्च संस्कृत व्याकरणस्य सार्वजनीनं महत्त्वम्। पाणिनि व्याकरणस्य प्रयोजनम्। पाणिनि व्याकरणस्य शब्दानुशासनं शब्दानुशासनस्य च रक्षा ऊहो लघु असन्देहश्चेति चत्वारि प्रयोजनानि। प्रयोजकं चैकम् आगमाख्यातिमिति प्रतिपादयुतं भगवान् पतञ्जलि रक्षोहागम लघुसन्देहाः प्रयोजनम् इति व्याहरण वेदमुख्यस्य शास्त्रस्य निरूपमं महिमानं वर्धयत। यद्यपि तेन कानि पुनः शब्दानुशासनस्य प्रयोजनानि रक्षोहागम लघुसन्देहा प्रयोजनम् इति व्याहरता पंचप्रयोजनानि शब्दानुशासनस्य सूचितानि। तथापि सूक्ष्मचिन्तनेन तद्भासस्य अस्फुटो अयमर्थो लभ्यते यदागमः प्रयोजक एव न प्रयोजनम् इति। अतएव आगमः खल्वपि इति भाष्यम् व्याचक्षानेन कैयटेन आगमः प्रयोजनः प्रवर्तको नित्यकर्मतां व्याकरणाध्ययनस्य दर्शयति। प्रयोजन शब्देन च फलम् प्रयोजकस्य उच्यते इति उक्तम्। रक्षापदेन चात्र वेदरक्षा गृह्यते सा च व्याकरणेनैव भवितुम् अर्हति। तथा हि देवा अदुहन् इति वेदे श्रूयते लोके तु अदुहत इति। तत्र लोके दृष्टं तलोपं वेदे दृष्ट्वा अवैयाकरणः भ्रान्तिमेत्य वेदं संशोधयन् विनाशेत्। वैयाकरणस्तु दुहेर्लङ्घोझस्या अदादेशे कृते लोपस्त आत्मनेपदेषु इति तलोपे बहुलं छन्दसि इति रुटि अडागमे च अदुहन् इति रूपं सिद्ध्यतीति। जानन् सिद्धं पाठं त्यक्त्वा पाठान्तरं न कल्पयेत् इति भवति व्याकरणेन वेदरक्षा। तदुक्तं भगवता लोपागम वर्णविकारज्ञो हि सम्यग् वेदान् परिपालिष्यति। अतएव उक्तं हरिणा जो आसन्नं ब्रह्मणस्तस्य तपसाम् उत्तमं तपः प्रथमं छन्दसामङ्गम प्राहुर्व्याकरणं बुधाः प्राप्तरूपविभागाया यो वाचः परमोरसः यतत् पुण्यतमं ज्योतिष तस्य मार्गोऽयं मंजसः। अर्थ प्रवृत्ति तत्वानां शब्दा एव निबन्धनम् तत्त्वावबोधं शब्दानां नास्ति व्याकरणादृते। प्रथमया कारिकया न केवलं रक्षा प्रत्युहत रक्षोहागम रूपाणि त्रीणि प्रयोजनानि प्रतिपादितानि भवन्ति। तत्र ब्राह्मण आसनम् इत्यंशेन वेदरक्षारूप समूहरूपञ्च प्रयोजनं विज्ञायते। तपसा उत्तमं तपः इत्यंशेन च ब्राह्मणेन निष्कारणो धर्मो वेदोऽध्येयो ज्ञेयश्च इत्यागमरूपः प्रयोजनः प्रतिपादितो भवति। अस्तु, नमो नमः।